हरिः ओं नमः सर्वेभ्यः। भाषापाकः तृतीयः इत्यस्य अद्य तृतीयः पाठः। येनाक्षरसमाम्नयमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अस्माकं पुस्तके विद्यमानानां लेखानां पञ्चवर्गाः कृताः वर्तन्ते। तत्र सुबन्तचिन्तनम् इति प्रथमः वर्गः अधीयमानः अस्ति। पूर्वस्मिन् वर्गे 209 इति यावत् लेखाः अधीताः। अद्य अग्रे सरामः। अग्रे विद्यमानाः पञ्चलेखाः 210, 11, 12, 13 and 14 इत्येतेषाम् अद्य अध्ययनं करिष्यामः। भाषापाकः तृतीयः इत्यस्मिन् पुस्तके विद्यमानः 10,200तमः पाठः उपसर्गाणां विषये। तत्रापि विशिष्टरूपेण दुस्, दुर्, निस्, निर इति सकारान्त रेफान्त उपसर्गस्य च विषये किञ्चित् चिन्तनं करोति। उपसर्गाणाम् आवली अत्र स्थापिता अस्ति। प्र, परा, अप, सम्, अनु, अव इति सर्वं। तत्र अस्याम् आवल्यां सर्वैः अपि इदं ज्ञातमेव स्यात्। तत्र निस् तथा निर इति द्वौ भिन्नौ उपसर्गौ स्थापितौ स्तः। नि इति अपि कश्चन उपसर्गः अस्ति, परन्तु सः भिन्नः। निस् तथा निर इत्येतयोः मध्ये बहुत्र सम्भ्रमः भवितुमर्हति। अनेनैव प्रकारेण दुस् तथा दुर् इति द्वौ उपसर्गौ तत्र स्थापितौ स्तः। एतयोः विषये अपि तत्र भ्रमः भवितुमर्हति। अतः अस्मिन् लेखे एतौ द्वौ युगलौ निस् तथा निर इति एकं, दुस् तथा दुर इति अपरम् इत्येतौ स्वीकृत्य एतयोः विषये किञ्चित् चिन्तनं कृतं वर्तते। तत्र अस्य अध्ययनात् पूर्वम् एकः विषयः आदौ ज्ञेयः। तत्र दुस् तथा दुर इत्येतयोः उपसर्गयोः उभयोः अपि अर्थः समानः। एवमेव निस् तथा निर उभयोः अपि अर्थः समानः अस्ति। केवलम् अर्थः इत्येव न, अपि तु प्रायेण सर्वत्र एतेषां प्रयोगेण रूपाणि अपि समानानि एव भवन्ति। तत् किमर्थमिति चेत् उपसर्गस्य पदसंज्ञा वर्तते, अतः पदान्ते विद्यमानस्य सकारस्य दुस् इत्यत्र तथा च निस् इत्यत्र विद्यमानस्य सकारस्य ससजुषोरुः इति सूत्रेण आदौ रेफादेशः भवति। अतः यद्यपि प्रक्रियायाः प्रारम्भे एकस्मिन् स्थले दुस् इति लिख्यते, अपरस्मिन् स्थले दुर् इति लिख्यते, तथापि तत्र प्रक्रियायाम् अग्रे ससजुषोरुः इत्यनेन सकारस्य ऋत्वे कृते अन्ते दुर् इत्येव श्रूयते, अतः अन्ते रूपमपि समानं भवति। अतः दुस् प्लस् गतिः इत्यत्र सकारस्य ऋत्वे कृते दुर् प्लस् गतिः दुर्गतिः। तत्र दुर् इत्येव उपसर्गः प्रारम्भे संस्थाप्यते चेदपि दुर् प्लस् गतिः दुर्गतिः इत्येव भवति। अनेनैव प्रकारेण निस् प्लस् अचिनोत्, तत्र सकारस्य ऋत्वे कृते निर प्लस् अचिनोत् निरचिनोत्। दुस् प्लस् चरितं, सकारस्य ऋत्वे कृते दुर् प्लस् चरितम्। अग्रे रेफस्य विसर्गः, विसर्गस्य सकारः, सकारस्य श्चुत्वे शकारः इति सर्वं रेफान्तः उपसर्गः स्यात्, सकारान्तः वा उपसर्गः स्यात्, उभयोः विषये समाना एव प्रक्रिया वर्तते। अतः प्रायेण सर्वत्र तत्र निस् अस्ति उत निर् अस्ति, तथैव दुस् अस्ति उत दुर् अस्ति इति सम्यक् रूपेण अस्माभिः वक्तुं न शक्यते। तस्य आवश्यकता अपि नास्ति। निस् भवेत् उत निर् भवेत्, अर्थः समानः, प्रक्रिया समाना, अन्तिमं रूपं समानम् इत्येव प्रायेण सर्वत्र दृश्यते। अतः प्राचीनकाले
भिन्नेषु व्याकरणेषु तत्र निस तथा निर इति द्वयोः उपसर्गयोः स्थाने एकः एव सकारान्तः वा रेफान्तः वा एकः एव उपसर्गः पाठ्यते स्म। तथैव दुस तथा दुर इत्येतस्य विषये अपि एकः एव उपसर्गः तत्र आसीत्। अतः प्राचीने काले एकः एव उपसर्गः तत्र व्याकरणे आसीत्। कालप्रभावेण तस्य द्वौ उपसर्गौ अभवताम् इति अस्मिन् सन्दर्भे बहूनां वैयाकरणानां मतं वर्तते। प्रातिशाख्ये इत्युक्ते वेदेषु यद् व्याकरणम् अस्ति, वेदाङ्गस्वरूपेण यत् व्याकरणं वर्तते, तत्र नो चेत् अन्येषु अपि केषुचन व्याकरणेषु केवलं 20 उपसर्गाः एव सन्ति। अस्याम् आवल्यां वस्तुतः 22 उपसर्गाः सन्ति, परन्तु निस निर इत्येतयोः एकस्य निष्कासनं, दुस दुर इत्यत्रापि एकस्य निष्कासनम् इति क्रियते चेत् तत्र आहत्य 20 एव उपसर्गाः भवन्ति। अनेन प्रकारेण निस तथा निर इत्येतयोः समानः अर्थः, दुस तथा दुर इत्येतयोः समानः अर्थः इति सामान्यरूपेण चिन्तनमस्ति। परन्तु पाणिनीयव्याकरणे पाणिनिना विशेषरूपेण दुस तथा दुर इति पृथग्रूपेण पाठितं दृश्यते। निस तथा निर इति पृथग्रूपेण पाठितं दृश्यते। किमर्थमिति चेत् निस नो चेत् दुस इत्यत्र सकारस्य ससजुषोरुः इति सूत्रेण यद् ऋत्वं क्रियते तत् कार्यं त्रिपाद्यां वर्तते। अष्टमाध्यायस्य द्वितीये पादे षट्षष्टितमं सूत्रं ससजुषोरुः इत्यनेन त्रिपादिसूत्रेण तत्र ऋत्वं भवति। अतः त्रिपाद्यां विद्यमानात् अस्मात् सूत्रात् पूर्वं नो चेत् सपादसप्ताध्याय्याम् अपि निर नो चेत् दुर इति रेफान्तोपसर्गस्य विषये यत् कार्यम् आचार्यैः उच्यते तत् कार्यं निस तथा दुस इत्येतयोः विषये नैव प्रवर्तते। Understand this point. The conversion of sa to ra is in tripadi. Therefore, any operation done on the ra in the sapada saptadhyayi will not be applicable over here. एतादृशं चिन्तनं क्रियते चेत् त्रिषु स्थलेषु रेफान्त उपसर्गस्य सकारान्त उपसर्गस्य च प्रयोगेण भिन्नं रूपं सिद्ध्यति। तत् कथमिति पश्यामः। तत्र अष्टमाध्यायस्य द्वितीये पादे 19 सूत्रम् उपसर्गस्य आयतौ इति सूत्रेण किमुच्यते? अय गतौ इति धातुः अस्ति। अस्मात् धातोः विहितस्य उपसर्गस्य यः रेफः तस्य लकारादेशः भवति। सर्वैः अपि अयं प्रयोगः पलायते इति बहुवारं कृतः। तत्र पलायते इत्यत्र मूलरूपेण परा इति उपसर्गः अस्ति। अयते इति अयधातोः रूपम् उभयोः एकत्रीकरणं यदा क्रियते तदा अनेन सूत्रेण रेफस्य लकारादेशः भवति। अतः पलायते इति रूपं सिद्ध्यति। अनेनैव प्रकारेण निर इति रेफान्तः उपसर्गः स्वीक्रियते चेत् निर प्लस अयते रेफस्य लकारादेशे कृते निलयते इति रूपं भवेत्। परन्तु एतत् सूत्रं निस इति उपसर्गस्य विषये दुस इति उपसर्गस्य विषये वा न भवितुमर्हति। किमर्थमिति चेत् निस उपसर्गस्य सकारस्य ऋत्वं ससजुषोरुः इति 8 to 66 इत्यनेन भवति। तद्ऋत्वम् अत्र लत्वस्य कृते असिद्धं वर्तते। अतः निस्दुसोः ऋत्वस्य असिद्धत्वात् तत्र लत्वं न। अतः निस प्लस अयते ससजुषोरुः इति ऋत्वे कृते निरयते। दुस प्लस अयते ससजुषोरुः इति ऋत्वे कृते दुरयते। अनेन प्रकारेण अत्र अयते इति धातोः प्रयोगे रूपं भिद्यति। अतः निरयते इति कस्य धातोः रूपम् इति चेत् निस् उपसर्गपूर्वकः अय धातुः। निलयते इति कस्य धातोः रूपम् इति चेत्
निर उपसर्गपूर्वकः अयधातुः अनेन प्रकारेण द्वयोः उपसर्गयोः आधारेण तत्र रूपं भिद्यति इति प्रथमम् उदाहरणम्। इतोपि उदाहरणद्वयं वर्तते। तत्र द्वितीयम् उदाहरणं कृदन्तप्रकरणे एकं सूत्रं वर्तते तृतीयाध्यायस्य द्वितीये पादे अन्तात्यन्ताध्वदूरपारसर्वानन्तेषु डः इति सूत्रमस्ति। सूत्रस्य अर्थः इदानीं नावश्यकः। तस्मिन् सूत्रे विद्यमानम् एकं वार्तिकं सुदूरोः अधिकरणे इति इदं वार्तिकम्। अस्य वार्तिकस्य कः अर्थः? दुर इति उपसर्गः विद्यते, तत्र गम इति धातोः अधिकरणे अर्थे ड प्रत्ययः भवति। स्पष्टीकरोमि। So if you have the dura plus gama, and if you want to indicate a place which is difficult to reach, you can apply the da pratyaya over there. So dukkhena gacchati asmin sthale, you need to indicate the place, adhikaranam. So dukkhena ityukte kashtena, सरलरूपेण गन्तुं न शक्यते, कष्टेन तत्र जनाः गच्छन्ति इत्यस्मिन् अर्थे दुर इत्यस्मात् उपसर्गात् गम इति धातुः ड इति प्रत्ययः प्रक्रियां कृत्वा दुर्ग इति शब्दः सिद्ध्यति। सो दुर्ग, फोर्ट, सामान्य रूपेण सः एव अर्थः। इट्स नॉट वेरी इजी टू क्लाइंब अ फोर्ट एंड रीच ऑन द टॉप। दुःखेन, दुःखेन इत्युक्ते नॉट सैडनेस, कष्टेन इति अर्थः, कृच्छ्रेण इति अर्थः। दुःखेन जनाः गच्छन्ति, कष्टेन जनाः गच्छन्ति इति अर्थः। एतादृशः ड इति प्रत्ययः कस्य उपसर्गस्य विषये भवति? तर्हि दुर् इति उपसर्गस्य विषये भवति। इदं सूत्रं वार्तिकं वा तृतीयाध्यायस्य द्वितीये पादे अस्ति। अतः दुस् इति उपसर्गस्य विषये ससजुषोरुः इति त्रिपादिसूत्रेण ऋत्वे कृते इदानीं तृतीयाध्यायस्य द्वितीये पादे विद्यमानस्य सूत्रस्य प्रयोगः न सम्भवति। अतः दुस् इत्यनेन सह गम इति धातोः ड प्रत्ययः न भवति। Now this is more of a theoretical description. एकवारं दुर इत्यनेन सह गम धातोः ड प्रत्यये कृते दुर्ग इति शब्दः सिद्ध्यति चेत् पुनः तस्यैव शब्दस्य सिद्ध्यर्थं दुस इत्यनेन सह किमर्थं सर्वा प्रक्रिया करणीया? So once you have the ready-made word durga, there is no point to repeat the same process with dusa. So the fact that dusa upasargasya upasthitau da pratyaya na bhavati is only theoretical. पूर्वं किम् आसीत्? पूर्वं रूपं तत्र भिन्नम् आसीत्। निरयते वर्सेस् निलयते। अत्र तादृशं नास्ति। अत्र केवलम् एकस्य उपसर्गस्य उपस्थितौ प्रत्ययविधानं सम्भवति, अपरस्य उपसर्गस्य उपस्थितौ प्रत्ययविधानं न सम्भवति इत्येव भेदः। तत्र तृतीयम् उदाहरणं कुश इति धातुः। कुश निष्कर्षे इति वस्तुतः सेट् धातुः अस्ति, परन्तु निर इति उपसर्गः तत्र प्रयुज्यते चेत् निरः कुशः इति सूत्रेण तत्र प्रक्रियायां वैकल्पिकः इडागमः भवति। कुत्रचित् इडागमः भवति, कुत्रचित् न भवति, उभयथा रूपं भवितुम् अर्हति इति आशयः। अतः निर प्लस कुश प्लस तुमुन् इत्यत्र इडागमे कृते निष्कोषितुम्, इडागमं विना निष्कोष्टुम् इति रूपद्वयं सिद्ध्यति। सूत्रे किमस्ति? निरः कुशः। निर उपसर्गस्य विषये इडागमः भवति। इदम् इडागमस्य वैकल्पिकं विधानं सप्तमाध्यायस्य द्वितीये पादे विद्यते। अतः निस इति उपसर्गस्य विषये एतादृशः इड् विकल्पः न भवति। निस प्लस कुश प्लस तुम इत्यत्र धातुः सेट् अस्ति, अतः नित्यमेव इडागमे कृते निष्कोषितुम् इति एकमेव रूपं सम्भवति। अतः अत्रापि रूपे भेदः जायते। निस इति उपसर्गस्य विषये निष्कोषितुम् इति एकमेव रूपं, निर इति उपसर्गस्य विषये तु निष्कोषितुं नो चेत् निष्कोष्टुम् इति रूपद्वयम् अत्र सम्भवति। एतत् सर्वम् उक्त्वा तदनन्तरम् अस्मिन् एव लेखे
कश्चन सम्पूर्णरूपेण भिन्नः विषयः वाक्यद्वयेन उक्तः अस्ति. So technically that topic should not be in this chapter at all. परन्तु तत्र आचार्य छात्र संवाद रूपेण विषयः उपस्थापितः. So students sometimes ask some tangential questions and acharya explains them. So तादृशः एव कश्चन भिन्नः प्रश्नः तत्र उपस्थापितः अस्ति. तस्य प्रश्नस्य तस्य उत्तरस्य च आशयः अयम्. इदानीं दुस तथा दुर इति उपसर्गयोः चिन्तनम् अस्माभिः क्रियमाणम् अस्ति. अस्मिन्नेव सन्दर्भे अयं प्रश्नः. दुस नो चेत् दुर प्लस् स्थितिः इति सन्धिः यदि क्रियते तर्हि तत्र सकारस्य ऋत्वे तदनन्तरं रेफस्य खरवसानयोः विसर्जनीयः, तदनन्तरं दुः प्लस् स्थिति इति स्थिते विसर्गस्य विसर्जनीयस्य सः इत्यस्य अपवादरूपेण वाशरी इति सूत्रेण विकल्पेन सकारः तत्र पक्षे विसर्गादेशः भवति. खर्परेशरी विसर्गलोपो वक्तव्यः इति तत्र विसर्गस्य लोपः अपि सम्भवति. So all this has been taught in Bhasha Paka 2 in details. अनेन प्रकारेण त्रीणि रूपाणि सम्भवन्ति. तर्हि एतेषाम् उच्चारणम् अपि तादृशं पृथक् पृथक् एव भवेत् इति अत्र आचार्यैः स्पष्टीकृतं वर्तते. If you want to retain the visarga, so this visargadesha part, तत्र विसर्गः अस्ति तस्य स्पष्टरूपेण उच्चारणं भवेत् दुः स्थितिः इति भवेत्. यदि विसर्गस्य सकारादेशः करणीयः तर्हि सकारद्वयं तदनन्तरं थकारः दुस्स्थितिः इति सकारद्वयः स्पष्टरूपेण उच्चारणीयः. यदि तत्र विसर्गस्य लोपः करणीयः तर्हि दुस्स्थिति इत्येव सरलरूपेण उच्चारणीयं. तत्र विसर्गस्य उच्चारः न भवेत्, सकारद्वयस्य अपि उच्चारणं न भवेत्. अनेन प्रकारेण यत्र विशेषरूपेण विसर्गस्य विषये यत्र विसर्गस्य कुत्रचित् अन्यस्मिन् वर्णे परिवर्तनं भवति, विसर्गस्य कुत्रचित् लोपः भवति, नो चेत् विसर्गस्य कुत्रचित् प्रकृतिभावः इत्युक्ते सः तादृशः एव तिष्ठति, एतेषु सर्वेषु स्थलेषु सम्यक् रूपेण ध्यानं दत्त्वा उच्चारणम् अपि करणीयम् इति सर्वः विषयः अस्मिन्नेव पाठे अन्ते आचार्यैः उक्तः वर्तते. अत्रैव भवतां पुस्तके विद्यमानस्य 10+200 पाठस्य अध्ययनं समाप्तम्. भाषापाकः तृतीयः इत्यस्मिन् पुस्तके विद्यमानः 11+200 पाठः नन्दिनी, वेरी वेल नोन वर्ड. रघुवंशे अपि अयं शब्दः प्रथमाध्याये विद्यते. अनिन्द्या नन्दिनी नाम धेनुराववृते वनात् इति तत्र नन्दिनी इति शब्दः पाठितः अस्ति. अस्य शब्दस्य व्युत्पत्तिः कीदृशी स्यात् अस्मिन् विषये इदानीम् अत्र चिन्तनं क्रियते. तत्र तृतीयाध्याये प्रथमे पादे नन्दिग्रहिपचादिभ्यो ल्युणिन्यचः इति सूत्रं वर्तते. पूर्वस्मिन् वर्गे अपि अस्माभिः रावण इति शब्दस्य अध्ययनसमये इदं सूत्रं दृष्टं. नन्दिग्रहिपचादिभ्यो ल्युणिन्यचः इत्यस्मिन् सूत्रे धातूनां त्रयः गणाः सन्ति. नन्द्यादिगणः, so नन्दी and others. Nandi is nanda plus णिच, that's nandi and others. ग्रहादिभ्यः णिनिः, so grahi and others. पचादिभ्यः अच, पच and others. धातूनां त्रयः गणः, प्रत्येकं गणस्य एकः प्रत्ययः, यथासङ्ख्यं तत्र त्रयः प्रत्ययाः पाठिताः वर्तन्ते. तत्र नन्दिनी इति शब्दस्य विषये किं ज्ञेयमिति चेत् नन्द्यादिगणे प्रथमः एव धातुः तत्र नन्दी, नन्द प्लस् णिच, अतः तस्मात् ल्यु इति प्रत्यये कृते. सो द फर्स्ट प्रत्यय ल्यु, not to be confused with lyuta. The first pratyay over here lyu, एतादृशे ल्यु प्रत्यये कृते नन्दन इति शब्दः सिद्ध्यति. तत्र सूत्रे अपि नन्दन इति शब्दस्य सिद्धिः दर्शिता वर्तते. अत्र नन्दन इति शब्दे कृते स्त्रीत्वं द्योतयितुम् अजाद्यतष्टाप् इति सूत्रेण टाप प्रत्ययः भवति,
येन नन्दना इति रूपं भवति. सो नन्दना इज ऑल्सो अ वैलिड वर्ड. नन्द्यादिगणे नन्द इति धातुः वर्तते, तस्मात् नन्दना इति शब्दः सिद्ध्यति. तत्र विद्यमानः द्वितीयः गणः ग्रह्यादिगणः, अस्य गणस्य धातुभ्यः णिनि इति प्रत्ययः वर्तते. नन्द प्लस णिच इत्यस्मात् धातोः णिनि प्रत्यये कृते प्रक्रिया इदानीं नावश्यकी. नन्दिन् इति नकारान्तं प्रातिपदिकं सिद्ध्यति. तत्र स्त्रीत्वे रुन्नेभ्यो ङीप् इति सूत्रेण ङीप् प्रत्यये कृते नन्दिनी इति रूपं भवति. अनेन प्रकारेण एकेनैव सूत्रेण नन्दना इति शब्दः, नन्दिनी इति शब्दः उभयथा सिद्ध्यति. तत्र अस्मिन् सन्दर्भे भवतां पुस्तके छात्रेण कश्चन प्रश्नः कृतः अस्ति. एकस्मिन्नेव सूत्रे ल्यू प्रत्ययः अपि तस्मादेव धातोः, णिनि प्रत्ययः अपि तस्मादेव धातोः इति कथम् इति कश्चन प्रश्नः पृष्टः अस्ति. तस्य किम् उत्तरम् इति चेत्, कृदन्तप्रकरणे वासरूपविधिः नाम कश्चन विधिः प्रवर्तते. वासरूपविधिः इत्यस्य अर्थः अयं, भिन्नाः प्रत्ययाः येषां दृश्यरूपं समानं नास्ति. So Liu is different looking, Rini is different looking. They are not similar looking. So two pratyayas which do not look like each other can be applied on the same dhatu. Iti kashchana tatra siddhantah vartate. तस्य सिद्धान्तस्य विषये इदानीं चिन्तनं मास्तु. केवलं पुस्तके निर्देशः कृतः अस्ति, अतः मया इदानीं तस्य उल्लेखः कृतः. अतः ल्यू तथा णिनि इति असरूपौ प्रत्ययौ, स्ट्रक्चर इज डिफरेंट. अतः ल्यू प्रत्ययः क्रियते चेत् णिनि प्रत्ययस्य बाधः भवेत्, णिनि प्रत्ययः क्रियते चेत् ल्यू प्रत्ययस्य बाधः भवेत् इति नास्ति. वासरूपविधिना द्वौ अपि प्रत्ययौ, तत्र द्वौ इत्युक्ते नॉट साइमल्टेनियसली, एकस्यां प्रक्रियायाम् एकः अपरस्यां प्रक्रियायाम् अपरः इति प्रत्ययद्वयमपि अवश्यं भवितुम् अर्हति. नो चेत् तत्र नन्द्यादिगणे नन्दधातुः, ग्रह्यादिगणे नन्दधातुः, अनेन प्रकारेण द्वयोः गणयोः अस्यैव धातोः उपस्थितिं दृष्ट्वा द्वौ प्रत्ययौ तत्र अवश्यं भवितुम् अर्हतः इति कथञ्चित् स्पष्टीकरणं दातुं शक्यते. मल्लिनाथेन अपि अनेनैव प्रकारेण ग्रह्यादिगणे विद्यमानं नन्द प्लस णिच इति धातुं स्वीकृत्य तत्र ऋन्नेभ्यो ङीप् इति सूत्रेण नन्दिनी शब्दस्य व्युत्पत्ति दत्ता अस्ति. अतः 1.82 रघुवंशे अनिन्द्या नन्दिनी नाम इत्यत्र नन्दिनी इति शब्दः नन्दयति इति व्युत्पत्त्या नन्दिनी, तत्र नन्दिग्रहिपचादिभ्यो ल्युञ्चः इति सूत्रे विद्यमानस्य ग्रह्यादिगणस्य संदर्भं स्वीकृत्य अस्य गणस्य विषये णिनि प्रत्ययः क्रियते. सः णिनि प्रत्ययः तेन अत्र कृतः अस्ति. अनेनैव प्रकारेण अत्र तेन व्युत्पत्तिः प्रदत्ता दृश्यते. बट देयर इज अ प्रॉब्लम. अत्र कश्चन संशयः, काचित् समस्या वर्तते. द प्रॉब्लम इज दैट वस्तुतः नन्दिग्रहि पचादिभ्यो ल्युणिन्यचः इति सूत्रं यदि पश्यामः तर्हि तत्र ग्रह्यादिगणे नन्द इति धातुः एव नास्ति. ग्रह्यादिगणस्य यत्र आवली दीयते, it starts from this point. So if you see this entire list, इति ग्रह्यादिः, अस्याम् आवल्यां कुत्रापि नन्द धातुः नास्ति. अतः गणपाठे ग्रह्यादिगणे नन्दी इति धातुः एव न वर्तते. तर्हि अत्र नन्दयति इति व्युत्पत्त्या णिनि प्रत्यये कृते नन्दिनी इति रूपं कथं सिद्ध्यति? So all that we talked in last 10 minutes was all incorrect, was all inappropriate. ग्रह्यादिगणे नन्द धातुः एव नास्ति. तथापि मल्लिनाथेन ग्रह्यादिगणे एव तस्य ग्रहणं कृतं दृश्यते. ग्रह्यादिगणः आकृतिगणः अस्ति. आकृतिगणः इत्युक्ते गणे विद्यमानान् शब्दान् विहाय अन्ये अपि शब्दाः तत्र शिष्टप्रयोगम् अनुसृत्य भवितुम् अर्हति इति स्वीकृत्य मल्लिनाथेन ग्रह्यादिगणे अयं धातुः स्वीकृतः अस्ति. अतः मल्लिनाथस्य मतेन नन्द इति धातुः अवश्यं ग्रह्यादिगणे विद्यते. अतः तेन नन्दयति इति व्युत्पत्त्या, इति क्रुद्ध व्युत्पत्त्या
कृत् प्रत्ययस्य आधारेण नन्दिनी इति शब्दः साधितः रघुवंशे व्याख्याने तत्र अस्माभिः दृश्यते। वस्तुतस्तु तद्धितप्रत्ययस्य आधारेण अपि नन्दिनी इति शब्दः सिद्ध्यति, सा व्युत्पत्तिः शब्दकल्पद्रुमे दत्ता वर्तते। नन्दः इत्युक्ते आनन्दः अस्य अस्ति, the one that is always happy, the one that is always satisfied, calm. नन्दः अस्य अस्ति इत्यस्मिन् अर्थे नन्द इत्यस्मात् प्रातिपदिकात् इनि इति प्रत्ययः भवति। अयं तद्धितप्रत्ययः। अत इनि ठनौ इति सूत्रेण इनि प्रत्ययः, इनि प्रत्यये कृते नन्दिन् इति शब्दः, तत्र स्त्रीत्वे पुनरेकवारं ऋन्नेभ्यो ङीत् इति नन्दिनी इति सः एव शब्दः सिद्ध्यति। अतः मल्लिनाथेन ग्रह्यादिगणस्य आकृतिगणत्वं स्वीकृत्य तत्र नन्दी इति धातुं संस्थाप्य कृद् प्रत्ययस्य आधारेण साहाय्येन वृत्तिः दत्ता वर्तते। शब्दकल्पद्रुमे तु तद्धितप्रत्ययस्य आधारेण वृत्तिः दत्ता अस्ति। तत्र अयमणिनि इति प्रत्ययः कृदन्तप्रकरणे सुप्यजातौ णिनिस्ताच्छील्ये इत्यनेन सूत्रेण अपि दीयते। So णिनि can be given by multiple sutras. सुप्यजातौ णिनिस्ताच्छील्ये इति सूत्रेण अपि णिनि प्रत्ययः दीयते, परन्तु तस्य सूत्रस्य तस्य प्रत्ययस्य सन्दर्भः भिन्नः अस्ति. That pratyaya requires additional words. It requires additional upasargas. None of that is present over here. अतः सुप्यजातौ णिनिस्ताच्छील्ये इत्यत्र विद्यमानः णिनि प्रत्ययः अत्र नास्ति. So again, this is a tangential question. Student reads something, understands half of it and asks to the teacher. That's exactly what is happening. कुत्रचित् तेन छात्रेण णिनि प्रत्ययः पठितः स्यात्, तर्हि तत्र नन्दिग्रहि पचादिभ्यो लुडिन्येचः इत्यत्रापि णिनि प्रत्ययः अस्ति, परन्तु तत्र कथञ्चित् संशयः भवितुम् अर्हति, आकृतिगणत्वं कथं स्वीकरणीयमिति। तर्हि तेन कुत्रचित् पठितं स्यात् सुप्यजातौ णिनिस्ताच्छील्ये इत्यत्रापि णिनि प्रत्ययः अस्ति। अतः आचार्येण तत्र किं स्पष्टीकरणं दत्तं? सुप्यजातौ णिनिस्ताच्छील्ये इत्यत्र विद्यमानः णिनि प्रत्ययः सम्पूर्णरूपेण भिन्नः, तस्य प्रयोगस्य कृते तत्र उपसर्गः आवश्यकः, नो चेत् तत्र किञ्चन सुबन्तम् उपपदम् आवश्यकं, तदत्र किमपि नास्ति। अतः तस्य प्रत्ययस्य अत्र चिन्तनं मास्तु। अत्र मल्लिनाथस्य मतं स्वीकुर्मश्चेत् ग्रह्यादिगणम् आकृतिगणरूपेण स्वीकृत्य तत्र णिनि प्रत्ययस्य आधारेण व्युत्पत्तिः दातुं शक्यते, नो चेत् शब्दकल्पद्रुमे यथा तद्धितप्रत्ययस्य आधारेण वृत्तिः दत्ता अस्ति तथापि दातुं शक्यते। अनेन प्रकारेण अत्र अस्मिन् लेखे नन्दिनी इति शब्दं स्वीकृत्य तस्य विषये भिन्नाः व्युत्पत्तयः चर्चिताः वर्तन्ते। अत्रैव भवतां पुस्तके विद्यमानस्य 11,200तमस्य पाठस्य अध्ययनं समाप्तम्। भाषापाकः तृतीयः इत्यस्मिन् पुस्तके विद्यमानः 12,200तमः पाठः द्वितीय इति शब्दं स्वीकृत्य अस्य शब्दस्य भिन्नानाम् अर्थानां चिन्तनं करोति। तत्र द्वितीय इति शब्दः वस्तुतः बहुअर्थः, बहवः अर्थाः सन्ति। मुख्यः अर्थः कः इति चेत् द्वयोः पूरणं, सेकेंड इत्यस्मिन् अर्थे द्वितीयः इति शब्दः सिद्ध्यति। So this particular phrase dvayoho puranam is also very interesting. Puranam means purayati, it completes. So the second entity will complete a pair. So unless there is a second entity, you cannot call it a pair. So dvayoho puranam, the one that completes a pair, iti dvitiyaha. Aneneva prakareణ trayanam puranam, the one that completes a triplet, is tritiyaha. चतुर्थः पंचमः अनेनैव प्रकारेण पूरणम means that last entity will
complete the set of that size. Anena prakareण अत्र very nice way of representing the last entity. So द्वितीयः इति शब्दः द्वयोः पूरणम् इत्यस्मिन् अर्थे प्रयुज्यते. तत्र द्वि इति शब्दात् तीय इति प्रत्ययः भवति, नो ब्रेनर. सो द्वेः तीयः इत्येव सूत्रं. द्वि प्लस तीय बिकम्स द्वितीय इति शब्दः तत्र सिद्ध्यति. स्त्रीलिंगे प्रयोगः इष्यते चेत् अजाद्यतष्टाप् इति टाप् प्रत्यये कृते द्वितीया इति उच्यते. सो द्वितीयः वृक्षः, सेकेंड ट्री, द्वितीया शाखा, द्वितीयं पुष्पम् इति उदाहरणानि. अयं तु द्वितीय शब्दस्य मुख्यः अर्थः, परन्तु भाषायां द्वितीय इति शब्दस्य अन्येपि अर्थाः सन्ति. पुत्रः इति अपि द्वितीयः इत्यस्मिन् अर्थे प्रयुज्यते. सहायः, helper. So even today, in the modern language we say second officer. So putraha, sahayaha इत्यस्मिन् अर्थे द्वितीयः इति शब्दः पुल्लिङ्गे प्रयुज्यते. पत्नी इत्यस्मिन् अर्थे. नो चेत् व्याकरणशास्त्रे विभक्तिः, सो प्रथमा विभक्तिः, द्वितीया विभक्तिः. नो चेत् त्रितिथिः, प्रतिपत्, and then there is द्वितीया. सो द्वितीया तिथिः इत्यादिषु भिन्नेषु अर्थेषु तत्र स्त्रीलिङ्गे प्रयोगः भवति. तत्र अमरकोशे अपि स्त्रीलिङ्गप्रयोगस्य उदाहरणं वर्तते. पत्नी पाणिगृहीती च द्वितीया सहधर्मिणी. सो पत्नी इत्यस्मिन् अर्थे तत्र द्वितीया शब्दः पाठितः अस्ति. ज्योतिषशास्त्रे सा चन्द्रस्य द्वितीयकलाक्रियारूपा. सो द फेज ऑफ द मून, द्वितीया तिथिः इत्यत्र शुक्लपक्षे it is the second one. Krishna pakshe 17th, because the 15 are to be counted starting from the amavasya and then two more, so 17. So shukla pakshe 2, krishna pakshe 17 iti anka bodhita. So if you keep on counting the tithis, the tithi that comes at the second number in the shukla paksha, similarly the tithi that comes in the 17th number which will appear in the krishna paksha. अनेन प्रकारेण तत्र द्वितीया इति तिथिः इति ज्योतिषे निर्देशः वर्तते. अनेन प्रकारेण अत्र द्वितीय इति शब्दस्य बहवः अर्थाः सन्ति. इदानीम् एतेषां सर्वेषाम् अर्थानां व्युत्पत्तिः कीदृशी इति चेत् कोशेषु, भिन्नेषु कोशेषु सर्वेपि द्वितीय शब्दाः समानरूपेण इव सिद्ध्यन्ति. So all द्वितीय words, if you want to derive, द्वेः तीयः इति सूत्रं, तत्र तीय इति प्रत्यये कृते द्वितीय इति शब्दः सिद्ध्यति. समानरूपेण एव सर्वेषामपि सिद्धिः वर्तते इति कोशकाराणां मतं वर्तते. And this is obvious also. If you look at all these, meanings, तत्र किम् अस्ति? पत्नी इत्युक्ते द्वितीया इत्युक्ते किम्? You have a family, so there is the husband and then there is wife. So it's actually second when you count. Vibhakti, it is second. Prathama vibhakti, dvitiya vibhakti. Tithihi, that's also second. Pratipad and then dvitiya. अतः एतेषु प्रायेण सर्वेषु अपि अर्थेषु पुत्रः इति अपि द्वितीयः किमर्थम् उच्यते? सो पिता अस्ति, पुत्रः अस्ति, पौत्रः अस्ति. So if you keep that generation, then he comes at the number 2. Similarly, सहायः इत्यत्र कश्चन मुख्यः प्रथमः अस्ति, तदनन्तरं सहायः इति द्वितीयः. Even today we say first officer, second officer. That's the sahaya. अतः सर्वत्र कथञ्चित् second इति अर्थः तत्र अस्ति एव. अतः सर्वेपि द्वितीय शब्दाः समानरूपेण इव सिद्ध्यन्ति इति उचितमेव मतं. कोशेषु तादृशं मतं वर्तते. तथापि भाष्यकारेण अस्मिन् विषये भिन्नं मतं प्रदर्शितमस्ति. तत्र अनेकमन्यपदार्थे, दिस् इस् द सूत्रं दैट गिव्स बहुव्रीहि समास. अनेकमन्यपदार्थे इत्यस्मिन् सूत्रे भाष्यकारः किं वदति? तीयान्तः इत्युक्ते तीय प्रत्ययान्तः, द्वे स्तीयः इति सूत्रेण सिद्धः. तीय प्रत्ययान्तः शब्दः अस्ति एव पूरणम् इत्यस्मिन् अर्थे, परन्तु अन्यः कश्चन द्वितीय इति शब्दः सहायवाची, हेल्पर इत्यस्मिन् अर्थे अपि प्रयुज्यते. तत्र यः सहायवाची तस्य इदम् अस्य सूत्रस्य व्याख्याने ग्रहणं कृतमस्ति. So we don't need to go in the details, but he says, he refers to a word called dvitiya, and then he says ayam dvitiya iti shabdah tiya pratyayantah nasti apitu sahaya ityasmin arthe prayuktah asti.
इति भाष्यकारेण तत्र प्रतिपादनं कृतमस्ति। अस्य कः अर्थः? पूरणार्थः द्वितीयः भिन्नः, सहायवाची द्वितीयः भिन्नः। यदि तादृशः अर्थः न स्यात् चेत् भाष्यकारः एतादृशं किमर्थं वदेत्? अतः तत्र पूर्णार्थकः द्वितीयः पृथक्, सहायवाची द्वितीयः पृथक् इति कैयटेन अस्य अर्थः स्वीकृतः अस्ति। अतः पूरणार्थे विद्यमानः द्वितीयशब्दः तु तीयप्रत्ययेन सिद्ध्यति, परन्तु सहाय इत्यस्मिन् अर्थे विद्यमानः द्वितीयशब्दः अव्युत्पन्नः अस्ति। इट कैनॉट बी ब्रोकन डाउन इनटू प्रकृति प्रत्यय इति अस्मिन् सूत्रे प्रदीपे कैयटेन निर्देशः कृतः वर्तते। अयमेव विषयः तत्त्वबोधिन्यामपि स्पष्टीकृतः अस्ति। सहायवाची द्वितीयशब्दः अव्युत्पन्नं प्रातिपदिकम्। सो वी हैव मेनी मीनिंग्स। तत्र केवलं सहाय इत्यस्यैव अत्र चिन्तनमस्ति, अन्येषाम् अर्थानां विषये किमपि नोच्यते। सहाय इत्यस्मिन् अर्थे एव अयं द्वितीयशब्दः अव्युत्पन्नं प्रातिपदिकम्। अयं तीयप्रत्ययान्तः नास्ति। इत्युक्ते तीयप्रत्ययेन यः द्वितीयशब्दः सिद्ध्यति सः सहायम् इत्यस्मिन् अर्थे नैव प्रयोक्तुं शक्यते इति अस्मिन् सन्दर्भे तत्त्वबोधिन्यां निर्देशः कृतः वर्तते। वस्तुतः एतत् सर्वं थ्योरिटिकल एव। तादृशम् एकवारं तीयप्रत्ययेन सह तस्य सिद्धिः क्रियते चेत् सहाय इत्यस्य विषये अपि तादृशी सिद्धिः कथञ्चित् साधुत्वम् अवश्यं प्राप्नुयात्, परन्तु भाष्यकारेण अत्र अयम् अव्युत्पन्नः शब्दः इति निर्देशः कृतः अस्ति। अस्मिन्नेव लेखे अग्रे पुनरेकवारं कश्चन भिन्नः विषयः आचार्येण अत्र उपस्थापितः अस्ति। सो तत्र पुनरेकवारं चर्चारूपेण तत्र लेखः प्रदर्शितः अस्ति। तत्र पत्नी इति विषयः आगतः। अतः पत्नी इत्यस्मिन् सन्दर्भे दार इति कश्चन शब्दः संस्कृते प्रायेण बहुवचने सहापि पुल्लिङ्गे भवति इति छात्रेण कुत्रचित् पठितं स्यात्। तस्मिन् विषये अत्र छात्रः प्रश्नं करोति। तस्य उत्तरार्थम् अत्र आचार्यः स्पष्टीकरोति। दार इति शब्दः पत्नी इत्यस्मिन् एव अर्थे, परन्तु बहुवचने पुल्लिङ्गे च प्रयुज्यते। You can only say daraha, which is pullinga bahuvachanam. Daraha, darau iti vaktum न शक्यते इति तत्र भाषायाः एव तादृशं वैशिष्ट्यम् अस्ति। अतः अमरकोशे भार्या जायाथ पुंभूमि दाराः स्यात्तु कुटुम्बिनी इति दाराः इति बहुवचने तत्र प्रयोगः क्रियते। कलत्रम इति नपुंसकलिङ्गे अपि भवति। So this is a very nice word. पत्नी इति स्त्रीलिङ्गे अस्ति, दाराः इति पुल्लिङ्गे अस्ति, कलत्रम इति नपुंसकलिङ्गे एकस्मिन्नेव अर्थे भवति। तर्हि तत्र दाराः इति शब्दस्य कीदृशी व्युत्पत्तिः, कः अर्थः इति चेत् तत्र अमरकोशस्यैव सुधा इत्याख्यायां व्याख्यायाम् अस्मिन् सन्दर्भे किञ्चित् चिन्तनं कृतमस्ति। So this actually is very unfortunate. The way this word has been derived is very bad. It might hurt some people's feelings, but I'm just going to, put it. It has a little bit of truth. It has a little bit of exaggeration. Sometimes it's completely incorrect, but I'll just put forth what has been written. So tatra daraha iti shabdaha dru ityasmat dhatoho siddhyati. Dru vidarane, to tear apart, to separate. So darayanti bhratrun. So two brothers who are staying together, when they individually get married, as a natural step, they will probably create separate houses and they'll have different families. So a single family gets broken down into two different families. This is the observation that is behind. That's why I said it's very unfortunate. This is the observation that is behind this particular derivation. Darayanti bhratrun. The wives, as if they make the brothers separate from each other. It may be physical separation of houses, it may be separation of inherited wealth, whatever. But दारयन्ति भातॄन् इत्यस्मिन् अर्थे द्रुधातोः दाराः इति शब्दः सिद्ध्यति इति अत्र अस्य शब्दस्य व्युत्पत्तिः दीयते। कुमारसम्भवे अपि अयमेव प्रयोगः। एते वयममी दाराः.
सो वयं बहुवचने अस्ति, एते बहुवचने अस्ति, अमी असौ अमु अमी बहुवचने अस्ति, दाराः बहुवचने, सो अत्र बहुवचने प्रयोगः कृतः दृश्यते। एतत् सर्वमुक्त्वा तत्र सुधाव्याख्याने कश्चन विशेषः निर्देशः अपि अस्ति. So this is actually I myself learned first time from this book. I have never seen it anywhere else. तत्र सुधाव्याख्याने कः विशेषः उच्यते इति चेत् दारा इति शब्दः स्त्रीलिङ्गे अपि वर्तते. सो दार इति पुल्लिङ्गे तु अस्ति एव, तस्य बहुवचने दाराः इति प्रयोगः भवति, परन्तु संस्कृते दारा इति मालाशब्दसदृशः आकारान्त स्त्रीलिङ्गः भिन्नः शब्दः अपि अस्ति, तस्यापि अर्थः पत्नी इत्येव। अतः तत्र सः किं स्पष्टीकरोति, दारशब्दः टाबन्तः अपि, टाबन्तः अजाद्यतष्टाप् इति सूत्रेण टाप् प्रत्यये कृते दारा इति शब्दः सिद्ध्यति। सो क्रोडाहारा तथा दारा त्रयः एते यथाक्रमम् एंड सो ऑन. सो दारा इति शब्दः आकारान्त स्त्रीलिङ्गः पत्नी इत्यस्मिन् अर्थे प्रयुज्यते इति कश्चन सिद्धान्तः इति कश्चन विषयः अत्र सुधाव्याख्यायां प्रोक्तः वर्तते. अतः दारा इति आकारान्तः शब्दः अपि भवेत्, परन्तु अकारान्त पुल्लिङ्गे नित्य बहुवचने तु दाराः इति शब्दः अवश्यं दृश्यते, सः अत्र मुख्यः विषयः. अनेन प्रकारेण अस्मिन् लेखे आदौ द्वितीय इति शब्दं तथा च अनन्तरं दार इति शब्दं स्वीकृत्य अनयोः शब्दयोः अर्थाः तथा च व्युत्पत्तिः अपि प्रदर्शिता वर्तते. अत्रैव भवतां पुस्तके विद्यमानस्य 12,200तमस्य पाठस्य अध्ययनं समाप्तम्. भाषापाकः तृतीयः इत्यस्मिन् पुस्तके विद्यमानः 13,200तमः पाठः पुत्र इति शब्दं स्वीकृत्य अस्य शब्दस्य उचितं लेखनम्, उचितम् उच्चारणं कीदृशम् अस्मिन् विषये किञ्चित् स्पष्टीकरोति. तत्र पुत्र त प्लस् र इति एकतकारयुक्तः प्रयोगः अपि श्रूयते, पुत्र द्वितकारकः प्रयोगः अपि श्रूयते, त प्लस् र. अतः पुत्र इति अपि बहुभिः प्रयुज्यते, पुत्र इति अपि बहुभिः प्रयुज्यते. तत्र कस्य साधुत्वमस्ति कस्य असाधुत्वमस्ति इत्यस्मिन् विषये अत्र चर्चा कृता अस्ति. तत्र पुत्र, सो वी स्टार्ट विथ एकतकारक वर्ड. सो पुत्र इति शब्दः पुनाति इति पुत्रः, the one who purifies. Purifies means what? He basically offers whatever offerings in the Shraddha and so on and can purify the deceased, the ancestors. So pu ityasmaत् धातोः पु प्लस् क्त्र इति प्रत्ययः भवति. पूर्हस्वश् इति उणादिपाठे सूत्रं विद्यते. अनेन सूत्रेण क्त्र इति प्रत्ययः भवति, तथा च ह्रस्वादेशः अपि भवति. सो पु प्लस् क्त्र, पु इति मूलरूपेण दीर्घः धातुः, तस्य ह्रस्वादेशः भवति. क्त्र इत्यत्र ककारः इत्संज्ञकः, तस्य लोपः. पु प्लस् त्र पुत्र इति एकतकारघटितं रूपं, तदनन्तरम् अनचिच इति द्वित्वे कृते द्वितकारघटितं रूपं पुत्र इति उभयोः शब्दयोः साधुत्वं वर्तते. इयं तु एका व्युत्पत्तिः अस्ति. पुनाति इत्युक्ते प्यूरिफैस्, क्लिन्सेस् इति पुत्रः. अपरा अपि एका व्युत्पत्तिः अस्ति. पुरु इति शब्दं स्वीकृत्य पुरुत्रायते. पुरु इत्युक्ते बहु, त्रायते इत्युक्ते रक्षति. सो बहु रक्षति. कथं रक्षति? निपरणं, सेम मीनिंग. निपरण means offering like rice or ghee or whatever. So you do those in the Shraddha vidhis and then it reaches the ancestors. So purutrayate niparanena, niparanat iti putraha. So same kind of
meaning is there, a little different vyutpatti. कथं सिद्ध्यति इति चेत् पुरु इति शब्दः तत्र त्रायते, त्रै इति धातुः, तत्र क इति प्रत्ययः. सो पुरु प्लस त्रै प्लस क, तत्र पुत्र इति शब्दः सिद्ध्यति. See, there is something missing over here. त्रै प्लस क becomes त्र. तत्र प्रक्रिया नावश्यकी, परन्तु त्रै प्लस क इति त्र इति भवति. परन्तु तत्र रु अपि अस्ति, अतः वस्तुतः पूरुत्र इति भवेत्, परन्तु रु इत्यस्य कथञ्चित् लोपः क्रियते. कथं क्रियते इति चेत् पृषोदरादीनि यथोपदिष्टम्. पूर्वस्मिन् वर्गे अपि मया अस्य सूत्रस्य उल्लेखः निर्देशः कृतः. यत्र कथञ्चित् कश्चन आदेशः आगमः करणीयः, परन्तु अष्टाध्याय्यां तादृशं सूत्रं नास्ति, तत्र शिष्टैः तादृशः आदेशः आगमः लोपः वा पृषोदरादीनि यथोपदिष्टम् इति सूत्रस्य आधारेण क्रियते. सो यथा उपदिष्टं, whatever is in the usage, accept it. So we will learn पृषोदरादीनि यथोपदिष्टम् इति सूत्रम् अधिकृत्य एव कश्चन अन्यः लेखः अपि अस्माकं पुस्तके अस्ति. तस्मिन् समये अस्य सूत्रस्य विषये अधिकं पश्यामः. परन्तु अत्र रु इत्यस्य लोपः कथं भवति इति चेत् पृषोदरादीनि यथोपदिष्टम् इति सूत्रेण रु इत्यस्य लोपे कृते पुत्र इति एकतकारघटितः शब्दः, तत्र पुनरेकवारम् अनचिच इति वैकल्पिके द्वित्वे कृते पुत्र इति द्वितकारघटितः शब्दः अपि सिद्ध्यति. तत्र तृतीया एका व्युत्पत्तिः दीयते. सो दिस इज अ फेवरेट पास टाइम ऑफ लिंग्विस्ट्स टू कीप ऑन डिराइविंग. पुत इति नरकस्य नाम. पुत इज वन ऑफ द नरकास. पुत इत्यस्मात् नरकात् त्रायते. So again the same meaning. If the offerings are done properly, the ancestors will not fall into that naraka. So पुत इत्यस्मात् नरकात् त्रायते सः पुत्रः. So तत्र पुत इति नरकस्य नाम, त्रै इति धातुः, क इति प्रत्ययः. So same as the previous, परन्तु पुरु इत्यस्य स्थाने पुत इति अस्ति. इदानीं त्रै प्लस क इत्यत्र त्र, and then there is an extra त. So अत्र मूलरूपेण एव द्वितकारघटितं रूपं सिद्ध्यति. पूर्वं किमासीत्? एकतकारघटितं रूपं निर्माय तत्र पुत्र इति द्वितकारघटितं रूपम् अस्माभिः अनचिच इति वैकल्पिके द्वित्वे कृते प्राप्तं. परन्तु अत्र तादृशं नास्ति. अत्र पुत प्लस त्र पुत्र इति द्वितकारघटितं रूपम् एव सिद्ध्यति. अस्मिन् सन्दर्भे मनुस्मृतौ अपि उच्यते, पुन्नाम्नो नरकाद्यस्मात् पितरं त्रायते सुतः तस्मात् पुत्र त प्लस त्र इति प्रोक्तः स्वयमेव स्वयंभुवा इति. अत्र पुत्र इत्यस्य स्थाने पुनरेकवारं पृषोदरादीनि यथोपदिष्टम् इति तकारस्य लोपे कृते पुत्र इति एकतकारघटितः शब्दः. So you either go from this side to this side or that side, the second side to first side. So पृषोदरादीनि यथोपदिष्टम् इति तकारस्य लोपे कृते पुत्र इति एकतकारघटितः शब्दः अपि सिद्ध्यति इति अत्र केचन पण्डिताः वदन्ति. अत्र सर्वत्र कः आशयः इति चेत् एकतकारकः पुत्र इति शब्दः, द्वितकारकः पुत्र इति शब्दः, उभयोः साधुत्वं वर्तते. वाचस्पत्यम् इत्यस्मिन् ग्रन्थे अपि अस्य एकतकारता द्वितकारता च इति उक्त्वा अस्य साधुत्वं प्रतिपादितम् अस्ति. अत्रैव भवतां पुस्तके विद्यमानः 13,200तमः पाठः समाप्तः. भाषापाकः तृतीयः इत्यस्मिन् पुस्तके विद्यमानः 14,200तमः पाठः वाग्मी. टू गकारास् आर् देयर. वाग्मी इति शब्दस्य विषये किञ्चित् स्पष्टीकरोति. तत्र सर्वप्रथमम् अस्य शब्दस्य कः अर्थः इति चेत् वाचालः, टॉकेटिव, द वन हू कीप्स एंड कीप्स एंड कीप्स ऑन टॉकिंग, तस्य निर्देशार्थं वाग्मी इति शब्दः प्रयुज्यते. सो वाचः अस्य अस्ति, द वन हू हैज स्पीच. इट कैन बी यूज्ड इन बोथ वेज. सो उत्तमः वक्ता तथा च
मौनमेव न स्वीकरोति, तूष्णीमेव न उपविशति, पुनः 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 वदति एव, उभयथा अस्य शब्दस्य प्रयोगः दृश्यते। अतः वाचः अस्य अस्ति इत्यस्मिन् अर्थे वाच इति प्रातिपदिकात्, स्पीच इति अर्थः, वाच इति प्रातिपदिकात् वाचो गमिनिः इति तद्धितप्रकरणे विद्यमानेन सूत्रेण गमिनि इति प्रत्ययः भवति। अत्र प्रत्यये गकारः अस्ति, अस्य गकारस्य इत्संज्ञा न भवति, लशक्व तद्धिते इति सूत्रम् अत्र न प्रयुज्यते। अत्र गकारः तद्धितप्रत्ययस्य गकारः अस्ति, लशक्व तद्धिते इत्यत्र अतद्धिते इति निर्देशः वर्तते। अतः अत्र गमिनि इति एतादृशः एव प्रत्ययः, वाच प्लस गमिनि इत्यत्र चोः कुः इति कुत्वे, झलां जशोन्ते इति जष्ट्वे, वाग प्लस गमिन् वाग्मिन् डबल गकार, अनचिच इति पुनरेकवारं द्वित्वे कृते ट्रिपल गकार। सो चकारस्य कुत्वे जष्ट्वे वाग्मि वाग्मिनौ इत्यादौ द्वयोः गकारयोः श्रवणं, तत्र द्वित्वं कृत्वा त्रयाणाम् अपि गकाराणां श्रवणं संभवति, एकस्य गकारस्य श्रवणं नास्ति। वाग्मिन् इत्यस्मात् एकस्य गकारस्य लोपं कर्तुम् अष्टाध्याय्यां सूत्रं न वर्तते। There are sutras like halo yamam yami lopaha jharo jhari savarne which typically help us to get rid of one letter that has been duplicated, but none of these sutras can be used over here. Atra eka gakara yuktam rupam nasti, atra gakara dvayasya adharena नो चेत् अनचिच इति द्वित्वे कृते गकारत्रयस्य आधारेण अत्र रूपं सम्भवति। एतत् सर्वम् उक्त्वा इदानीं, now the real interesting part starts here. अत्र अनचिच इति सूत्रस्य विषये युष्माकं लेखे किञ्चित् चिन्तनं कृतमस्ति। सो अनचिच इति सूत्रस्य कः अर्थः, सर्वैः अपि इदं सूत्रम् अवश्यं पठितं स्यात्। सो अचः परस्य यरः द्वे वा स्तः न तु अचि, अचः परस्य यरः द्वे वा स्तः न तु अचि। सो अच् वर्णात् परः यर् वर्णः आगच्छति, तदनन्तरम् अग्रे अच् वर्णः नास्ति चेत् द्वित्वं भवति इति सामान्यरूपेण अनचिच इति सूत्रस्य आशयः। अतः अत्र किमस्ति, वाग्मि इत्यत्र अच् वर्णात् इत्युक्ते आकारात् अनन्तरं गकारः अस्ति, तस्मात् अनन्तरम् अच् वर्णः नास्ति, बिकॉज देयर इज एनीवे सेकंड गकार। अतः अत्र द्वित्वं कृते once again a new गकार can be added, वाग्मि इति गकारस्य द्वित्वम् अनचिच इत्यनेन संभवति। अस्य अनचिच इति सूत्रस्यैव संदर्भे पाणिनिना द्वित्वविषयकानि अन्यानि सूत्राणि पाठितानि वर्तन्ते। तत्र पाणिनिना किं कृतमस्ति इति चेत्, अनचिच इत्यत्र तेन कथं द्वित्वं भवति इति एकं मतं प्रदर्शितं। तदनन्तरं त्रिप्रभृतिषु शाकटायनस्य इत्यस्मिन् सूत्रे अस्मिन्नेव सन्दर्भे शाकटायनः किं वदति तद् पाणिनिना उक्तमस्ति। तदनन्तरम् अस्मिन्नेव द्वित्वस्यैव सन्दर्भे शाकल्यः किं वदति तत् पाणिनिना उक्तमस्ति। तदनन्तरम् अस्मिन्नेव सन्दर्भे अन्ये आचार्याः किं ब्रुवन्ति तत् अपि पाणिनिना उक्तमस्ति। सो अत्र अस्मिन् प्रकरणे पाणिनि has become very generous and he keeps on collecting opinions from others. सो अनचिच इति सूत्रं तस्य स्वस्य मतं, तेन सूत्रेण विकल्पेन द्वित्वं भवति। सो ऑल दीस सूत्रास आर एप्लीकेबल टू दिस वाग्मी वर्ड। अनचिच इत्यनेन विकल्पेन द्वित्वं भवति। तदनन्तरं त्रिप्रभृतिषु शाकटायनस्य इति सूत्रमस्ति, तेन पुनरेकवारं विकल्पेन द्वित्वं भवति, परन्तु तस्य कारणं भिन्नं। So we do not need to go in the detailed meaning of the sutras, just understand what is the general conclusion. So anachicha ityanena dvitvam bhavati because of one reason, त्रिप्रभृतिषु शाकटायनस्य इत्यनेन द्वित्वं भवति some other reason, सर्वत्र शाकल्यस्य इति शाकल्यस्य मतेन द्वित्वमेव न भवति, दीर्घादाचार्याणाम् इति अन्येषाम् आचार्याणां मतेन अपि द्वित्वं न भवति, परन्तु तस्य भिन्नं कारणं। So basically this looks like a veil of various opinions just dumped together.
अहमिदं वदामि, शाकटायना इदं वदति, शाकल्या इदं वदति, अन्ये आचार्याः इदं वदन्ति, and so on. This is not how the typical structure of Ashtadhyayi looks like. Ashtadhyayi is not a collection of opinions of hundreds of grammarians. पाणिनेः मतेन किं किं भवति तस्य तत्र सम्यक् रूपेण विवरणमस्ति. अतः अत्र अस्मिन्नेव प्रकरणे एतत् सर्वं किमर्थं पाणिनिना संस्थापितम्? If we want to learn Shakatayana's grammar, we will go to his grammar. If you want to learn Shakalya's grammar, we will go to his grammar. What is the point in dumping all the opinions over here? Iti कश्चन विषयः वैयाकरणैः अस्मिन् सन्दर्भे चर्चितः वर्तते. तत्र व्याख्यानेषु अस्मिन् सन्दर्भे भिन्नानि स्पष्टीकरणानि दत्तानि सन्ति. लघुशब्देन्दुशेखरे नागेशेन अत्र किमुक्तम्? इदं सूत्रत्रयं वा विकल्पस्य मतभेद प्राप्त व्यवस्था बोधनार्थम्. तस्मिन् काले जनानां भिन्नानि मतानि आसन्. So there were groups of people who strictly followed Shakatayana. There were some other group of people who strictly followed Shakalya, and they had significant difference of opinion in this particular aspect. अतः अत्र पाणिनिना अस्य सर्वस्य अत्र वर्णनं कृतम् इति अस्मिन् सन्दर्भे नागेशेन उक्तमस्ति. अस्य व्याख्यानस्य विस्तरेण चर्चा इदानीं नावश्यकी, परन्तु तस्य आशयः अयं मतभेद प्राप्त व्यवस्था बोधनार्थं. तत्र समाजे यादृशानां मतानां व्यवस्था आसीत् तस्य स्पष्टीकरणार्थम् इदं तत्र पाणिनिना एतानि सर्वाणि सूत्राणि, एकस्य मतम्, अपरस्य मतं, तृतीयस्य च मतं वा एतत् सर्वं स्थापितं वर्तते. सूत्रत्रयमपि इत्युक्ते अनचि च इति सूत्रं विहाय अन्यानि त्रीणि सूत्राणि सूत्रत्रयमपि तथा इति बोध्यम् इति अत्र सः वदति. परन्तु अस्मिन् सन्दर्भे भट्टोजी दीक्षितेन प्रौढमनोरमायां कश्चन भिन्नः विषयः, भिन्नं चिन्तनं कृतमस्ति. अत्र प्रौढमनोरमायां भट्टोजी दीक्षित, he is very straightforward. He says एकवारम् अनचि च इति वदामश्चेत् अन्यानि सूत्राणि तत्र नैव आवश्यकानि वर्तन्ते. अतः सर्वत्र शाकल्यस्य इति सूत्रं तत् प्रपञ्चभूतं पूर्वोत्तरसूत्रम्. So if you go to the list, सर्वत्र शाकल्यस्य इति सूत्रं तथा च तत् प्रपञ्चभूतं पूर्वं सूत्रम् उत्तरं सूत्रम्. Essentially these three sutras, त्रिप्रभृतिषु शाकटायनस्य, सर्वत्र शाकल्यस्य and दीर्घादाचार्याणाम्. So अत्र सर्वत्र शाकल्यस्य इति सूत्रं तत् प्रपञ्चभूतं पूर्वोत्तरसूत्रद्वयं नारम्भणीयम्. तेन किमुच्यते? पाणिनि should not have constructed these sutras at all इति अत्र तस्य चिन्तनं प्रौढमनोरमायां वर्तते. अयमेव विषयः अग्रे बालमनोरमायां दीर्घादाचार्याणाम् इत्यत्रापि वासुदेवदीक्षितेन उक्तः अस्ति. अनचि च इत्येव द्वित्वविकल्पसिद्धौ त्रिप्रभृतिषु इत्यादि सूत्रत्रयं नारम्भणीयम् इति प्रौढमनोरमायां स्थितम्. अतः नागेशस्य मतं भिन्नं वर्तते. अत्र बालमनोरमाकारस्य प्रौढमनोरमाकारस्य च मतं भिन्नं वर्तते. अनेन प्रकारेण अस्मिन् सन्दर्भे भिन्नेषु व्याख्यानेषु भिन्नः विषयः उपस्थापितः अस्ति. एतत् सर्वम् उक्त्वा अग्रे वाग्मी इति एकगकारघटितस्य रूपस्य असाधुत्वं तत्र पुस्तके दत्तमस्ति. यथा मया पूर्वमुक्तं वाग्मी इति द्विगकारघटितः शब्दः एव प्रयोक्तव्यः. एकगकारघटितं रूपं साधु नास्ति इति तत्र आचार्यैः स्पष्टीकृतं वर्तते. परन्तु कुत्रचित् वैयाकरणैः कथञ्चित् अस्य रूपस्य साधुत्वं प्रदर्शितम् अस्ति. So what happens is some teacher somewhere uses this ekagakara-ghatitam vagmi rupam, and then his students, they don't want to hurt him, so they try hard to find out some kind of justification for making that form correct. तथैव कथञ्चित् वैयाकरणैः अस्य साधुत्वं प्रदर्शितमस्ति. तत्र कातन्त्रव्याकरणं, पाणिनिव्याकरणमपि नास्ति, कातन्त्रव्याकरणं. तत्र कातन्त्रव्याकरणे दुर्गासिंहस्य उणादिपाठे वचेर्मिनि चस्य गः इति किञ्चित् सूत्रं वर्तते. तत्र वच इति धातोः मिनि इति प्रत्ययः प्रक्रियायां चकारस्य गकारः.
सो वच प्लस मिनि, वच बिकम्स वाच, उपधा वृद्धिः भवति, वाच प्लस मिनि, चकारस्य गकारादेशे कृते वाग्मिन् इति कथञ्चित् रूपं सिद्ध्यति इति एकं सूत्रं तत्र वर्तते। पाणिनीय व्याकरणस्य अपि वाचो गमिनिः इति सूत्रम्, अस्य सूत्रस्य वाचः गमिनिः इति कथञ्चित् पृथग् रूपेण भिन्न रूपेण विग्रहः क्रियते। So you don't say gmini is the pratyaya, you say ga plus minihi, vachaha gaminihi, minihi iti pratyayah asti, ga iti tu chakarasya adesha रूपेण विधीयते। अतः वाचः गमिनिः इति विग्रहं कृत्वा वाच इति शब्दात् मिनि प्रत्ययः गकारः च तत्र अन्तादेशरूपेण भवति इति अर्थः अत्र क्रियते। सो वाच प्लस मिनि वाग, चकारस्य गकारः वाग प्लस मिनि वाग्मिन् इति तत्र शब्दः सिद्ध्यति। अत्र कश्चन प्रश्नः भवेत्, वाक् प्लस मय इत्यत्र प्रत्यये भाषायां नित्यमिति वाङ्मय इत्येव रूपं भवति, तथैव अत्रापि वाग् प्लस मिनि वाङ्मिन् नकारः भवेत्, प्रत्यये भाषायां नित्यम् इति अनुनासिकादेशे कृते गकारः तत्र भवेत् इति कश्चन तत्र पूर्वपक्षः, कश्चन प्रश्नः। तर्हि तत्र गकारस्य अनुनासिकः किमर्थं न भवति इति चेत् सूत्रे एव गकारस्य स्पष्टविधानात् तस्य अनुनासिकादेशः न भवति इति कथञ्चित् स्पष्टीकरणं कैश्चन पण्डितैः दीयते। सो दिस् इस् ऑल वन साइडेड आर्ग्युमेंट, एकदेशी उक्तिः अस्य वस्तुतः शिष्टैः साधुत्वं नैव स्वीकृतमस्ति। इनफैक्ट इन योर बुक there is one more derivation that is given which is actually incorrect. So on page number 22 तत्र सरस्वती कंठाभरणे वचेः गश्च इति सूत्रेण वाग्मिः इति रूपं साधितम् इति किंचन वाक्यं वर्तते। सो दैट इज एक्चुअली नॉट करेक्ट। वचेर गश्च इति सूत्रमस्ति सरस्वती कंठाभरणे, वी हैव सरस्वती कंठाभरणम् ऑन आवर वेबसाइट। सो वचेर गश्च इति सूत्रमस्ति, तत्र नुः इति प्रत्ययः अस्ति, अनेन प्रत्ययेन वग्नुः इति शब्दः सिद्ध्यति। So if you go to Kosha and search for Vagnu, you will see that sutra Vacher Gascha Vagnu iti shabdah siddhyati. So we keep that aside, typing mistake, but we still have Vachehe Mini Chasya Gaha, and we also have Vacho Gminihi. अनेन प्रकारेण कथञ्चित् तत्र वाग्मी इति एकगकार घटितं रूपम् आचार्यैः के कैश्चित् आचार्यैः कैश्चित् छात्रैः इति वदामः स्थापितं पुरस्कृतं वर्तते, परन्तु तस्य सम्यक् साधुत्वं नास्ति। एतत् सर्वं युष्माकं पाठे उक्तं वर्तते। अत्रैव भवतां पुस्तके विद्यमानः 14,200तमः पाठः समाप्तः।